मूकपञ्चशती आर्याशतकं श्लोकास् 31 to 40। वीक्ष्ये महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहं कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भम् कुड्मलितकुचकिशोरैः कूर्वाणै काञ्चिदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपथं शम्भुः सुकृतसंभारैः अङ्कितकचेन केनचिद् अन्धङ्करणौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम् उररीकरोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पमुचितकेलनम् ऊर्वेदरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसल्लापसारयाथार्ध्यम् पुञ्जितकरुणमुदञ्चित सिञ्चितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकि मूलधनम् लोलहृदयोऽस्मि शम्भोर्लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दर्वमास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटी वशंवदीभूता पुरशत्रितये त्रेधा पुरन्द्रिरूपा त्वमेव कामाक्षी।